पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः। गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः। गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः। उदरं पातु हृद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः। पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा। कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा। विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः। पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभावा। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः। गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः। गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः। उदरं पातु हृद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः। पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा। कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा। विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः, पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभावा। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरूपात्वसुरान्तकः गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः उदरं पातु हृद्गेहि हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः, पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभावा। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरूपात्वसुरान्तकः गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः उदरं पातु हृद्गेहि हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा। कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा। विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः। पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभावा। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः। गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरूपात्वसुरान्तकः। गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः। उदरं पातु हृद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः। पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः। वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा। कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः। श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा। विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः। पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम्। इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभावा। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरूपात्वसुरान्तकः गुह्यं वज्रतमः पातु जघनन्तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रजीवनः उदरं पातु हृद्गेही हृदयं च महाबलः। वक्षो वालायुधः पातु स्तनौ चामित्रविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमाञ्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्दौ मतिमतां वरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्यप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्नानकरो भ्रुवौ मे पातु सर्वदा कामरूपकपोले मे फालं वज्रनखोऽवतु। शिरमे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकळेबरम्। मामह्नि पातु सर्वज्ञ पातु रात्रौ महायशा विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः पठेच्च शृणुयान्नरः। फलश्रुति दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरं सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवत्तत्तुभ्यं सकलमपि स्वयामाञ्जनेयवृत्तम्। आपिजनिजनरक्षणैकदीक्षा वशगतदीय महामनुप्रभा।